नर श्री नर नारायण नरनारायणावोचतुः नमस्ते गणनाथाय भक्तसंरक्षकाय ते भक्तेभ्यो भक्तिदात्रे वै हेरम्बाय नमो नमः अनाथानां विशेषेण नाथाय गजवक्त्रिने चतुर्बाहुधरायैव लम्बोदरनमोऽस्तु ते डुण्ढये सर्वसाराय नानाभेदप्रचारिणे भेदहीनाय देवाय नमश्चिन्तामणे नमः सिद्धिबुद्धिपते तुभ्यं सिद्धिबुद्धिस्वरूपिणे योगाय योगनाथाय शूर्पकर्णाय ते नमः सगुणाय नमस्तुभ्यं निर्गुणाय परात्मने सर्वपूज्याय सर्वाय देवदेवाय ते नमः ब्रह्मा ब्रह्मणे तुभ्यं सदा शान्तिप्रदायका सुखशान्तिधरायै वा नाभिशेषाय ते नमः पूर्णाय पूर्णनाथाय पूर्णानन्दाय ते नमः योगमायाप्रचालाय खेलकाय नमो नमः अनादये नमस्तुभ्यमादिमाध्यान्तमूर्तये स्रष्ठे पात्रे च संहत्रे सिंहवाहाय ते नमः गताभिमानिनां तस्त्वमेवात्र न संशयः तेन हेरं विनायका नमोऽस्तु ते किं स्तुवस्त्वाम् गणाधीश योगाभेदमयम् परम् अतस्त्वाम् प्रणमा वै तेन तुष्ठो भव प्रभो एवमुक्त्वा न तौ तत्र नरनारायणावृषी तावुत्ताप्यगणेशाना उवाच गणनिस्वनः हेरम्भ उवाच वरं चित्तेप्सितं दास्यामि भ्रूतम् भक्तियन्त्रितः महाभागावादिमुनि योगमार्गप्रकाशकौ भवत्कृतमिदं स्तोत्रं मम प्रीतिकरं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदं तथा यद्यदिच्छति तत्तद्वै दास्यामि स्तोत्रपाठतः मम भक्तिप्रदं चैव भविष्यति सुसिद्धिदम् इति श्रीमन्मुद्गळे महापुराणे तृतीयेखण्डे नरनारायणकृतश्री हेरम्भस्तुतिः